आदिदेवा नमस्तुभ्यं प्रसीधा मम भास्करा दिवाकरा नमस्तुभ्यं प्रभाकरा नमोऽस्तु ते सप्तास्मरदमारूढं प्रचण्डं कस्य पाद्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहं लोहितं रथमारूढम् सर्वलोकापितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहं त्रैगुण्यं च महासूरं ब्रह्मविष्णो महेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहं बृहृतं तेजसं पुण्यं वायुराकाशमेव च प्रभुवं सर्वलोकानं तं सूर्यं प्रणमाम्यहं बन्धुकापुष्पसङ्कासं हारकुण्डलभूषितं एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहं विश्वेशं विश्वकर्त रां महातेजप्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यं जगतान्नाथं ज्ञानविज्ञानमोक्षधं महापापहरं देवं तं सूर्यं प्रणमाम्यहं सूर्याष्टकपटे नित्यं ग्रहपीडा णासनम् अपुत्रो लभतो पुत्रं दरिद्रो धनवान् भवेत् अमिषं मधुपानं च यं करोतिरविदिने सप्तचर्मा भविद्रोकी जर्मचर्मा धरिद्रता श्रीतैलामधुमांसाने मधुमांसानि दुरवेदिने ज्ञा व्याधिसोकधारिज्यं सूर्यलोकं सगस्यति